अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे त्रयोविंशः सर्गः। इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिश्य च ततः सर्वा राक्षसीर्निर्जगामः। निष्क्रान्ते राक्षसेन्द्र तु पुनरन्तःपुरं गते राक्षस्यो भीमरूपास्ताः सीतां समभिदुद्रुवुः। ततः सीतामुपागम्य राक्षसः क्रोधमूर्च्छिताः परं परुषया वाचा वैदेहीमिदमब्रुवन् पौलस्तस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीतेन बहुमन्यसे। ततस्वेकजटा नाम राक्षसी वाक्यमब्रवीत् आमन्त्र्य क्रोधतां राक्षी सीतां करतलोधरीं प्रजापतीनां षण्णां तु चतुर्दोऽयं प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः पुलस्तस्य तु तेजस्वी महर्षिर्मनसुः सुतः नाम्ना स विस्रावा नाम प्रजापतिः समप्रभः तस्य पुत्रो विशालाक्षी रावणः शत्रुरावणः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि मयोक्तं चारु सर्वाङ्गि वाक्यं किं नानुमन्यसे। ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत् विवर्त्य नयने कोपात् मार्जारसदृशे क्षणा येन देवता स्त्रियः स्त्रिंसत् देवराजश्च निर्जिता तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। ततस्तु प्रगुसा नाम राक्षसी क्रोधमूर्च्छिता भर्तः सयन्ती तथा घोरम् इदं वचनमब्रवीत् वीर्योत्सक्तस्य सूरस्य सङ्ग्रामेष्वनिवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लप्स्यसे प्रियां बहुमतां भार्यां त्वक्त्वा राजा महाबलः सर्वासां च महाभागां त्वामुपैष्यति रावणः समृद्धं स्त्रीसहस्रेण नाम रत्नोपशोभितम् अन्तःपुरं समुत्सृज्य त्वामुपैष्यति रावणः अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत् असकृद्देवता युद्धे नागगन्धर्वदानव निर्जितः समरे येन सते पार्श्वमुपागतः तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमद्य राक्षसेन्द्रस्य भार्या त्वं नेच्छसेधमे। ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत् यस्य सूर्यो न तपति भीतो यस्य च मारुतः न वाति स्मायुतापाङ्गे किं त्वं तस्य न तिष्ठसि पुष्पवृष्टिं च तरवं मुमुचर्यस्य वैभयात् शैलाच्च शुभ्रूपानीयं जलदाच्च यदेच्छति तस्य नैऋत राजस्य राजराजस्य भामिनी किं त्वं न कुरुषे बुद्धिं भार्यार्थे रावणस्य हि साधु ते तत्त्वतो देवी कथितं साधु भामिनी गृहाण सुस्मिते वाक्यम् अन्यथा न भविष्यसि। इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे त्रयोविंशः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे चतुर्विंशः सर्गः। ततः सीतामुपागम्य राक्षस्यो विकृताननाः परुषं परुषा नार्यार् ऊचुस्तां वाक्यमप्रियम् किं त्वमन्तःपुरे सीते सर्वभूतमनोहरे महार्हसयनोपेते न वासमनुमन्यसे मानुषी मनुषश्चैव भार्या त्वं बहुमन्यसे
प्रत्याहारमनोरामात् न त्वं जातु भविष्यसि त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरं भर्तारमुपसङ्गम्य विहरस्व यथा सुखम् मानुषी मानुषं तं तु राममिच्छसि शोभने राज्यभ्रष्टमसिद्धार्थं विक्लवं त्वमनिन्दिते राक्षसीनां वचः श्रुत्वा सीता पद्मनिवेक्षणा नेत्राभ्यामश्रुपूर्णाभ्याम् इदं वचनमब्रवीत् यदिदं लोकविद्वष्टम् उदाहराथ सङ्गताः नैतन्मनसि वाक्यं मे किल्बिषं प्रतिभादिवः न मानुषी राक्षसस्य भार्या भवितुमर्हसि कामं कादता मां सर्वा न करिष्यामि वो वचः दीनो वा राज्यहीनो वा यो मे भर्ता स मे गुरुः तं नित्यमनुरक्तास्मि यथा सूर्यं सुवर्चला यथा सची महाभागा सक्रं समुपतिष्ठति अरुन्धती वसिष्ठं च रोहिणी शशिनं यथा लोपामुद्रा यदागस्त्यं सुकन्या च वनं यथा सावित्री सत्यवन्तं च कपिलं श्रीमती यथा सौदासं मदयन्ती वा केशिनी सगरं यथा नैषदं दमयन्तीव भैमी पतिं मनुव्रता तदाहमिक्ष्वाकुवरं रामं पतिमनुव्रता सीताया वचनं श्रुत्वा राक्षसस्क्रोधमूर्छिताः वत्सयन्ति स्म पुरुषैर्वाक्यैर्रावणचोदिताः अवलीनः स निर्वाक्यो हनुमान् सिंसुपाद्रुमे सीतां सन्तर्जयन्ति सार् राक्षसीरशृणोत्कपिः तामविक्रम्य संक्रुद्धा वेपमानं समन्ततः भृंशं संलिलीहोद्दीप्तान् पराम्भान् दशनच्छदान् ऊचुश्च परमक्रुद्धः प्रगृहस्यो परस्वधान् नेयमर्हति भर्तारं रावणं राक्षसाधिपम् संवत्स्यमाना भीमाभिर्राक्षसीभिर्वरानना सा बाष्पमुपमार्जन्ती सिंसुपां तामुपागमत् ततस्तां सिंसुपां सीता राक्षसीभिः समावृता अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता तां कृशां दीनवदनां मलिनाम्बरधारिणीं वत्सयां चक्रिरे सीतां राक्षस्यस्तां समन्ततः ततस्तां विनता नाम राक्षसी भीमदर्शना अब्रवीत् कुपिताकारकराळनिर्नतोधरी सीते पर्याप्तमेतावत् भर्तुः स्नेहो निदर्शितः सर्वत्रातिकृतं भद्रे व्यसनायोपकल्पते परितुष्टास्मि भद्रन्ते मानुषस्ते कृतो विधिः ममापि तु वच पद्यं ब्रुवन्या कुरु मैथिली रावणं भज भर्तारं सर्वरक्षसां विक्रान्तं रूपवन्तं च सुरेशमिव वासवं दक्षिणं त्यागशीलं च सर्वस्य प्रियदर्शनं मानुषं कृपणं रामं त्यक्त्वा रावणमाश्रय दिव्याङ्गरागा वैदेही दिव्याभरणभूषिता अद्य प्रभृति सर्वेषां लोकानामीश्वरी भव अग्ने स्वाहा यथा देवी सचीवेन्द्रस्य शोभने किं ते रामेण वैदेही कृपणेन गतायुषा एतदुक्तं
युक्तं च मे वाक्यं यदि त्वं न करिष्यसि अस्मिन् मुहूर्ते सर्वास्त्वां भक्षयिष्यामहे वयम् अन्या तु विकटा नामा लम्बमानपयोधरा अब्रवीत् कुपिता सीतां मुष्टिमुद्यम्य गर्जति बहून्यप्रियरूपाणि वचनानि सुधुर्मते अनुक्रोशान्मृदुत्वाच्च सोढानि तव मैथिली न च न कुरुषे वाक्यं हितं कालपुरःसरम् आनीतासि समुद्रस्य पारमञ्झिर्दुरासदम् रावणन्तःपुरं घोरं प्रविष्टा चासि मैथिली रावणस्य गृहे रुद्धाम् अस्माभिस्तु सुरक्षितां न त्वां शक्तः परित्रातुम् अपि साक्षात् पुरन्दरः कुरुष्व हितवादिन्या वचनं मम मैथिली अलमश्रुप्रपातेनात्यज शोकमनर्धकम् भज प्रीतिं प्रहर्षं च त्यजैतां नित्यधैन्यतां सीते राक्षसराजेन सह क्रीडयथा सुखम् जानासि हि यथा वीरुस्त्रीणां यौवनमध्रुवम् यावन्न ते व्यतिक्रामे तावत् सुखमवाप्नुहि उद्यानानि च रम्याणि पर्वतोपवनानि च सह राक्षसराजेन चरत्वं मदिरेक्षणे स्त्रीसहस्राणि ते सप्तवशेश्चान्तस्ति सुन्दरी रावणं भज भर्तारं सर्वरक्षसाम् उत्पाट्य वाते हृदयं भक्षयिष्यामि मैथिली यदि मे व्याहृतं वाक्यं न यातावत् करिष्यति ततश्चण्डोदरी नाम रक्षसी क्रोधमूर्छिता भ्रामयन्ती महच्चूलम् इदं वचनमब्रवीत् इमां हरिणलोलाक्षिं त्रासोत्कम्पिपवयोधराम् रावणेन हृतां दृष्ट्वा दौहृदो मे महानभूत् यकृत्प्लीहं मतोत्पीडं हृदयं च न सबन्धनम् आन्त्राण्यपि तदा शीर्षं कादेयमिति मे मतिः ततस्तु प्रगुसा नाम रक्षसी वाक्यमब्रवीत् कण्ठमस्यानुशंसायाः पीडयाम किमास्यते निवेद्यतां ततो राज्ञे मानुषी सा मृतितेह नात्र कच्चन सन्देहः कदा तेति स वक्ष्यति ततस्त्वजामुखी नाम रक्षसी वाक्यमब्रवीत् विशस्येमां ततः सर्वाः समान् कुरुत पीलुकान् विभजाम ततः सर्वा विवादो मे न रोचते पेयमानीयतां क्षिप्रं लेह्यमुच्चावचं बहु ततः शूर्पणखा नाम रक्षसी वाक्यमब्रवीत् अजामुख्या यदुक्तं हि तदेव मम रोचते सुराचानीयतां क्षिप्रं सर्वशोकविनाशिनी मानुषं मां समास्वाद्य नृत्यामोत निकुम्भिलाम् एवं संवत्स्यामानसा सीता सुरसुतोपमा राक्षसीभिः सुघोराभिर्धैर्यमुत्सृज्य रोधति इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 14 सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 15 सर्गः। तथा तासां वदन्तीनां परुषं दारुणं बहु राक्षसीनाम सौम्यानां रुरोधजनकात्मजा एवमुक्ता तु वैदेही राक्षसीभिर्मनस्विनी उवाच परमत्रस्ता बाष्पगद्गदया गिरा न मानुषी राक्षसस्य भार्या भवितुमर्हति कामं कादता मां सर्वा न करिष्यामि वो वचः
सा राक्षसीमध्यगता सीता सुरसुतोपमा न शर्मलेभे दुःखार्ता रावणेन च तर्जिता वेपते स्माधिकं सीता विशन्ति वाङ्गमात्मनः वने यूथपरिभ्रष्टा मृगीकोकैरिवात्थिता सात्वशोकस्य विपुलां शाखामालम्ब्य पुष्पितां चिन्तयामास शोकेन भर्तारं भग्नमानसा सा स्नपयन्ती विपुलौ स्तनौ नेत्रजलस्रवैः चिन्तयन्ती न शोकस्य तदान्तमधिगच्छति सा वेपमाना पतिता प्रवाते कदली यथा राक्षसीनां भयत्रस्ता विवर्णवदनाभवत् तस्या सा दीर्घविपुला वेपन्त्या सीतया तथा ददृशे कम्पिनी वेणी व्यालीव परिसर्पति सा निःश्वसन्ती दुःखार्ता शोकोपहत चेतना आत्ता व्यसृजद दुस्राणि वैधिली विललापः हा रामेति च दुःखार्ता हा पुनर्लक्ष्मणेति च हा स्वश्रुमम कौसल्ये हा सुमित्रेति भामिनी लोकप्रवादः सत्योऽयं पण्डितैः समुदाहृतः अकाले दुर्लभो मृत्युस्त्रिया वा पुरुषस्य वा यत्राहमेवं क्रूराभिर्राक्षसीभिर्हातिता जीवामि हीना रामेण मुहूर्तुमपि दुःखिता एषाल्पपुण्या कृपणा विनिशिष्यम्यनाथवत् समुद्रमध्ये नौः पूर्णा वायुवेगैरिवाहता भर्तारं तमपश्यन्ति राक्षसी वशमागता सीधामि खलु शोकेन कूलं तोयहतं यथा तं पद्मदलपत्राक्षं सिंहविक्रान्तगामिनं धन्या पश्यन्ति मे नातं कृतघ्नं प्रियवाधिनं सर्वथा तेन हीनाया रामेण विदितात्मना तीक्ष्णं विषमिव स्वाध्या दुर्लभं मम जीवितं कीदृशं तु मया पापं पुरा जन्मान्तरे कृतं येनेदं प्राप्यते दुःखं मया घोरं सुधारुणम् जीवितं त्यक्तुमिच्छामि शोकेन महता वृथा राक्षसीभिश्च रक्ष्यान्ता रामो नासाध्यते मया दुःखिस्तु खलु मानुष्यं दिगस्तु परवस्यतां न शक्यं यत् परित्युक्तम् आत्मच्छन्देन जीवितम् इत्यार्षे श्रीमद्रामायणे आदिकाव्ये सुन्दरकाण्डे 15 सर्गः।